तिष्ठति सांगुलं पुरुष एवेदगुं सर्वं यद्भूतं च भाव्यं उतामृतशेषानो जदन्नेनातिरोऽधि एतावान् समहिमातो जायाश्च पुरुषः पादौ स विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध उदेत पुरुषाः पादौ सेहाववत् पुनः ततो विख्वं विक्रामशासेनानशने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अतिर्ष्यत पश्चादमो मे मथो पुरः तस्मात् जग्ना सर्वहूतरिचः सामानि जग्निरे छन्दा पुंसि जग्निरे तस्मात् जो तस्मात् जायत तस्मात् स्वा अजायन्त जे केचो भयादतः गावोः जग्निरे तस्मात् तस्मात् जाता अजावयः तञ्जग्नं बर्हिः प्रोक्षन् पुरुषं जातमकृतः तेन देवा अयजन्त साध्यारिखयस्य जे यत्पुरुषं व्यदतुः कथिता विकल्पयन् मुखं किं स्यासीत् किं बाहो किमोरोपादा उच्यते ब्राह्मणो सम्मुखमासीद् बाहुराजन्यः कृतः ओरो तत् सजद्वेश्यापद्भ्यागुं शूद्रो अजायत।